नत्वे वा मै चातुलासन्नत्वम् दोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां तिक्षस्व भारत यं हिलौ व्यक्रयन्त्ये से पुरुषं पुरुषर्षः समदुःखसुखीरं सोरत्वाय कल्पते विद्यते भावो नाभावो विद्यते सतः उभयो इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्विद्ध स्म भारत य एनो वेत्ति हन्ता नैयश्चैनं मन्यते हतम् तौ न विजानीतो नायं हन्ति न हन्यते न जायते पुरुषः पार्थगङ्गात यति हन्तिकम् वा It, yes कश्चिदेन आश्चर्यवत् पदति तथैव चान्यः आश्चर्यवच्चै नमन्यश्नो दिश्नु कश्चित् देहि कामात्मान स्वर्गपरा जन्म कर्मफलप्रदाम् क्रियाविशेषबहुलाम् भोगैश्वर्यगतिम् प्रति भोगैश्वर्यप्रसक्तानान्तया करुत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न निर्द्वन्द्वो नित्यसत्त्वस्थो क्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संस्कृतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भू माते सम्भोस्वकर्मणि कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा स्थितधी किम् प्रभाषेत किमासीतौ प्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् आत्मन्ये आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनास्तु हेषु विगतः स्पृहः ीररागभयक्रोधस्ति तदीर्मुदिरुच्यते यः सर्वत्रा नभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न समुद्रमा प्रविशन्ति अद्वत्